नृसिंहकवचम् वक्ष्ये प्रह्लादेनोदितम् पुरा सर्वरक्षाकरम् पुण्यम् सर्वोपद्रवनाशनम् सर्वसम्पत्करम् चैव स्वर्गमोक्षप्रदायकम् ध्यात्वा नृसिंहम् देवेशम् हेमसिंहासनस्थितम् विवृतास्यम् त्रिनयनम् शरदिन्दुसमप्रभम् लक्ष्म्यालिङ्गितवामाङ्गम् विभूतिभिरुपाश्रितम् चतुर्भुजम् कोमलाङ्गम् स्वर्णकुण्डलशोभितम् श्रिया सुशोभितोरस्कम् रत्नकेयूरमुद्रितम् तप्तकाञ्चनसङ्काशम् पीतनिर्मलवाससम् इन्द्रादिसुरमौलिष्ठः स्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वम् शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानम् मुदान्वितम् स्वहृत्कमलसंवासम् कृत्वा तु कवचम् पठेत् नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः सर्वगोपीस्तम्भवासः पालम् मे रक्षतु ध्वनिम् नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिम् मे पातु हरिः मुनिवर्यास्तुतिप्रियः नासाम् मे सिंहनासस्तु मुखम् लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहो रसनाम् मम वक्त्रम् पात्विन्दुवदनः सदा प्रह्लादवन्दितः नृसिंहः पातु मे कण्ठम् स्कन्धौ भूभरणान्तकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ करौ मे देववरदो नृसिंहः पातु सर्वतः हृदयम् योगिसाध्यश्च निवासम् पातु मे हरिः मध्यम् पातु हिरण्याक्ष वक्षः कुक्षिविदारणः नाभिम् मे पातु हरिः स्वनाभि ब्रह्म संस्तुतः ब्रह्माण्डकोटयः कट्याम् यस्यासौ पातु मे कटिम् गुह्यम् मे पातु गुह्यानाम् मन्त्राणाम् गुह्यरूपदृक् ऊरो मनोभवः पातु जानुनी नररूपदृक् जङ्घे पातु धराभारा हर्ता योऽसौ नृकेसरी सुरराज्यप्रदः पातु पादौ मे हरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनुम् महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्याम् सौम्या भीषणविग्रहः ईशान्याम् पातु भद्रो मे सर्वमङ्गलदायकः संसारभयतः पातु मृत्योर्मृत्युर्नृकेसरी इदम् नृसिंहकवचम् प्रह्लादमुखमण्डितम् भक्तिमान् यः पठेत् नित्यम् सर्वपापैः प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यम् यम् कामयते कामम् तम् तम् प्राप्नोत्यसंशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदिव्यानाम् ग्रहाणाम् विनिवारणम् वृश्चिकोरगसम्भूत विशापहरणम् परम् ब्रह्मराक्षसयक्षाणाम् दूरोत्सारणकारणम् भूर्जे वा तालपत्रे वा कवचम् लिखितम् शुभम् करमूले धृतम् येन सिद्ध्येयुः कर्म सिद्धयः देवासुरमनुष्येषु स्वम् स्वम् एव जयम् लभेत् एकसन्ध्यम् त्रिसन्ध्यम् वा यः पठेन्नियतो नरः सर्वमङ्गलमाङ्गल्यम् भुक्तिम् मुक्तिम् च विन्दति 32,000 पठेत् शुद्धात्मभिर्नृभिः कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम् तिलकम् बिभ्र्याद्यस्तु तस्य ग्रहभयम् हरेत् त्रिवारम् जपमानस्तु दत्तम् भार्याभिमन्त्र्य च प्राशयेद्यम् नरम् मन्त्रम् नृसिंहध्यानमाचरेत् तस्य रोगाः प्रणश्यन्ति ये च स्युः कुक्षिसम्भवाः किमत्र बहुनोक्तेन नृसिंहः सदृशो भवेत् मनसा चिन्तितम् यत्तु स तच्चाप्नोत्यसंशयम् गर्जन्तम् गर्जयन्तम् निजभुजपटलम् स्फोटयन्तम् हरन्तम् दीप्यन्तम् दापयन्तम् दिवि भुवि दितिजम् क्षेपयन्तम् क्षिपन्तम्
क्रन्दन्तम् रोषयन्तम् दिशि दिशि सततम् संहरन्तम् भरन्तम् वीक्षन्तम् घूर्णयन्तम् करनिकरशतैर्दिव्यसिंहम् नमामि इति श्रीब्रह्माण्डपुराणे प्रह्लादोक्तम् श्रीनरसिंहकवचम् सम्पूर्णम्।